सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमस्य दशकस्य 12 श्लोकः। सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे स पद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः। पदच्छेदः। सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सः पद्मजन्मा विधिः आविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः। अन्वयः। सम्फुल्लपत्रे नितरां विचित्रे भवद्वीर्यधृते तस्मिन् सरोजे स्वयं प्रबुद्धाखिलवेदराशिः पद्मजन्मा सः विधिः आविरासीत्। एवं भगवन्नाभिकमलम् उपवर्ण्य अनन्तरं तस्मिन् पूर्वकल्पावसाने भगवति निलीय प्रसुप्तस्य ब्रह्मणः प्रादुर्भावम् आह। तस्मिन् सरोजे पद्मजन्मा सः विधिः आविरासीत्। कीदृशे सरोजे विधिः आविरासीत्? सम्फुल्लपत्रे नितरां विचित्रे भवद्वीर्यधृते तस्मिन् सरोजे। सम्फुल्लपत्रे सम्फुल्लानि पत्राणि यस्मिन् तस्मिन् सम्यक् विकसितदले सम्यक् फुल्लानि विकसितानि पत्राणि यस्मिन् तत् तथा तस्मिन् कमले नितरां विचित्रे नितराम् अत्यर्थम् अतिशयेन विचित्रे विशेषेण चित्रे अत्यद्भुते विस्मयो अद्भुतम् आश्चर्यं चित्रम् इति कोशे। असाधारण्यात् विस्मयजनके असामान्ये भवद्वीर्यधृते भवतः वीर्येण धृते ईश्वरस्य योगैश्वर्येण योगबलेन प्रतिष्ठिते तस्मिन् सरोजे अनुपदं वर्णिते तस्मिन् सरोजे कमले विधिः आविरासीत्। किं लक्षणः सः? स्वयं प्रबुद्धाखिलवेदराशिः। स्वयं प्रबुद्धः अखिलानां समस्तानां वेदानां राशिः यस्य सः स्वयं प्रकाशितः प्रबुद्धः शब्दतः अर्थतश्च अधिकतः वेदराशिः वेदसमूहः परोपदेशं विना उपदेशनिरपेक्षं प्रबुद्ध ऋग्यजुस्साम अथर्वाख्य चतुर्वेदसमूहः स्वतः सर्वज्ञः इति भावः। स्वयं प्रबुद्धाखिलवेदराशिः पद्मजन्मा पद्मे जन्म यस्य सः व्यधिकरणबहुव्रीहिः भगवतः विष्णोः नाभिसरोरुहोत्पन्नः पद्मसम्भवः ब्रह्मा सः यः भगवति विष्णो निलीय दिनावसाने निद्राम् उपगतः सः विधिः ब्रह्मा आविरासीत् तस्मिन् कमले प्रादुरभवत्। आविः इति अव्ययं प्रत्यक्षार्थे। पद्मजन्मा सः विधिः तस्मिन् सरोजे आविरासीत्। अत एव पद्मजन्मा इति नाम अपि आसीत्। सम्यग् विकसिते आश्चर्यजनके भगवतो विष्णोः वीर्येण धृते तस्मिन् कमले स्वयं प्रबुद्ध चतुर्वेद समूहः ब्रह्मा प्रादुरभूत् इति। सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे स पद्मजन्मा विधिराविरासीत्
स्वयं प्रबुद्धाखिलवेदराशिः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।